श्रीगुरुभ्यो नमः। श्रीगुरुभ्यो नमः। शुक्लाम्बरधरं विष्णुं। शुक्लाम्बरधरं विष्णुं। शशिवर्णं चतुर्भुजं। शशिवर्णं चतुर्भुजं। प्रसन्नवदनं ध्यायेत्। प्रसन्नवदनं ध्यायेत्। सर्वविघ्नोपशान्तये। सर्वविघ्नोपशान्तये। व्यासं वसिष्ठनप्तारं। व्यासं वसिष्ठनप्तारं। शक्ते पौत्रमकल्मषं। शक्ते पौत्रमकल्मषं। पराशरात्मजं वन्दे। पराशरात्मजं वन्दे। शुकतातं तपोनिधिं। शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय। व्यासाय विष्णुरूपाय। व्यासरूपाय विष्णवे। व्यासरूपाय विष्णवे। नमो वै ब्रह्मनिधये। नमो वै ब्रह्मनिधये। वासिष्ठाय नमो नमः। वासिष्ठाय नमो नमः। अविकाराय शुद्धाय। अविकाराय शुद्धाय। नित्याय परमात्मने। नित्याय परमात्मने। सदैकरूपरूपाय। सदैकरूपरूपाय। विष्णवे सर्वजिष्णवे। विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण। यस्य स्मरणमात्रेण। जन्म संसारबन्धनात्। जन्म संसारबन्धनात्। विमुच्यते नमस्तस्मै। विमुच्यते नमस्तस्मै। विष्णवे प्रभ विष्णवे। विष्णवे प्रभ विष्णवे। ॐ नमो विष्णवे प्रभ विष्णवे। ॐ नमो विष्णवे प्रभ विष्णवे। श्री वैशम्पायन उवाच। श्री वैशम्पायन उवाच। श्रुत्वा धर्मानशेषेण। श्रुत्वा धर्मानशेषेण। पावनानि च सर्वसः। पावनानि च सर्वसः। युधिष्ठिरः शान्तनवम्। युधिष्ठिरौ शान्तनवम्। पुनरेवाभ्यभाषत। पुनरेवाभ्यभाषत। युधिष्ठिर उवाच। युधिष्ठिर उवाच। किमेकं दैवतं लोके। किमेकं दैवतं लोके। किं वाप्येकं परायणं। किं वाप्येकं परायणं। स्तुवन्तः कं कमर्चन्त। स्तुवन्तः कं कमर्चन्त। प्राप्नुयुर्मानवा शुभम्। प्राप्नुयुर्मानवा शुभम्। को धर्मः सर्वधर्माणां। को धर्मः सर्वधर्माणां। भवतः परमो मतः। भवतः परमो मतः। किं जपन्मुच्यते जन्तु। किं जपन्मुच्यते जन्तु। जन्म संसारबन्धनात्। जन्म संसारबन्धनात्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभ विष्णवे। ॐ नमो विष्णवे प्रभ विष्णवे। श्री वैशम्पायन उवाच। श्रुत्वा धर्मानशेषेण पावनानि च सर्वसः युधिष्ठिर। जन्तु जन्म संसार बन्धना।